हरि ओम। ओम श्री परमात्मने नमः। अथ द्वादशोऽध्यायः शाङ्करभाष्यम्। श्रीमद्भगवद्गीता द्वितीयप्रभृतिषु अध्यायेषु विभूत्यन्तेषु परमात्मनो ब्रह्मणः अक्षरस्य विध्वस्तसर्वविशेषणस्य उपासनमुक्तम्। सर्वयोगैश्वर्य सर्वज्ञानशक्तिमत्सत्त्वोपाधेः ईश्वरस्य तव च उपासनं तत्र तत्र उक्तम्। विश्वरूपाध्याये तु ऐश्वरम् आद्यं समस्तं जगदात्मरूपं विश्वरूपं त्वदीयं दर्शितम् उपासनार्थम् एव त्वया। तच्च दर्शयित्वा उक्तवानसि मत्कर्म कृन्मत्परमो इत्यादि। अतः अहम् अनयोः उभयोः पक्षयोः विशिष्टतरबुभुत्सया त्वां पृच्छामि इति। अर्जुन उवाच। एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। एवमिति अतीतानन्तरश्लोके उक्तमर्थं परामृशति मत्कर्मकृत् इत्यादिना। एवं सततयुक्ताः नैरन्तर्येण भगवत्कर्मादौ यथोक्ते अर्थे समाहिताः सन्तः प्रवृत्ता इत्यर्थः। ये भक्ताः अनन्यशरणाः सन्तः त्वां यथा दर्शितं विश्वरूपं पर्युपासते ध्यायन्ति। ये च अन्ये अपि त्यक्तसर्वैषणाः सन्न्यस्तसर्वकर्माणो यथा विशेषितं ब्रह्म अक्षरं निरस्तसर्वोपाधित्वात् अव्यक्तम् अकरणगोचरं यद्धि लोके करणगोचरं तद्व्यक्तम् उच्यते। अञ्जेः धातोः तत्कर्मत्वात्। इदं तु अक्षरं तद्विपरीतं शिष्टैः च उच्यमानैः विशेषणैः विशिष्टं तद्ये च अपि पर्युपासते। तेषाम् उभयेषां मध्ये के योगवित्तमाः के अतिशयेन योगविदः इत्यर्थः। श्रीभगवानुवाच। ये तु अक्षरोपासकाः सम्यग्दर्शिनो निवृत्तैषणाः ते तावत् तिष्ठन्तु। तान् प्रति यद्वक्तव्यं तद् उपरिष्टाद् वक्ष्यामः। ये तु इतरे मय्यावेश्य मनो ये मान्नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमामताः। मयि विश्वरूपे परमेश्वरे आवेश्य समाधाय मनो ये भक्ताः सन्तः मां सर्वयोगेश्वराणाम् अधीश्वरं सर्वज्ञं विमुक्तरागादिक्लेशतिमिरदृष्टिं नित्ययुक्ताः अतीतानन्तराध्यायान्तोक्तश्लोकार्थन्यायेन सततयुक्ताः सन्तः उपासते श्रद्धया परया प्रकृष्टया उपेताः ते मे मम मताः अभिप्रेताः युक्ततमाः इति। नैरन्तर्येण हि ते मच्चित्ततया अहोरात्रम् अतिवाहयन्ति अतो युक्तं तान् प्रति युक्ततमा इति वक्तुम्। किम् इतरे युक्ततमाः न भवन्ति न, किन्तु तान् प्रति यद्वक्तव्यं तच्छृणु। ये त्वक्षरमनिर्देश्यमव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यञ्च कूटस्थमचलं ध्रुवं। ये तु अक्षरम् अनिर्देश्यम् अव्यक्तत्वात् अशब्दगोचरम् इति न निर्देष्टुं शक्यते। अतः अनिर्देश्यम् अव्यक्तं न केन अपि प्रमाणेन व्यज्यते इति अव्यक्तं पर्युपासते परिसमन्तादुपासते। उपासनं नाम यथाशास्त्रम् उपास्यस्य अर्थस्य विषयीकरणेन सामीप्यमुपगम्य तैलधारावत् समानप्रत्ययप्रवाहेण दीर्घकालं यत् आसनं तदुपासनम् आचक्षते। अक्षरस्य विशेषणम् आह सर्वत्रगं व्योमवद्व्यापी अचिन्त्यं च अव्यक्तत्वाद् अचिन्त्यं। यद्धि करणगोचरं तन्मनसा अपि चिन्त्यं तद्विपरीतत्वाद् अचिन्त्यम् अक्षरं कूटस्थम्। दृश्यमानगुणम् अंतर्दोषं वस्तु कूटं कूटरूपं कूटसाक्ष्यम् इत्यादौ कूटशब्दः प्रसिद्धो लोके। तथा च अविद्यादि अनेकसंसारबीजवत् अंतर्दोषवत् मायाव्याकृतादिशब्दवाच्यं मायान्तु प्रकृतिं विद्यान् मायिनं तु महेश्वरं मम माया दुरत्यया इत्यादौ प्रसिद्धं यत् तत्कूटं तस्मिन् कूटे स्थितं कूटस्थं तदध्यक्षतया। अथवा राशिः इव स्थितं कूटस्थम् अतएव अचलं यस्मादचलं तस्माद् ध्रुवं नित्यम् इत्यर्थः। सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। सन्नियम्य सम्यग् नियम्य संभृत्य इन्द्रियग्रामम् इंद्रियसमुदायं
सर्वत्र सर्वस्मिन् काले समबुद्धयः समातुल्या बुद्धिः येषाम् इष्टानिष्टप्राप्तौ ते समबुद्धयः ते ये एवं विधाः ते प्राप्नुवन्ति माम् एव सर्वभूतहिते रताः न तु तेषां वक्तव्यं किञ्चित् मां ते प्राप्नुवन्ति इति। ज्ञानी त्वात्मैव मे मतम् इति हि उक्तं न हि भगवत्स्वरूपाणां सतां युक्ततमत्वम् अयुक्ततमत्वं वा वाच्यं किन्तु क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। क्लेशः अधिकतरो यद्यपि मत्कर्मादिपराणां क्लेशः अधिक एव क्लेशः अधिकतरः तु अक्षरात्मनां परमार्थदर्शिनां देहाभिमानपरित्यागनिमित्तः। अव्यक्तासक्तचेतसाम् अव्यक्ते आसक्तञ्चेतो येषान्ते अव्यक्तासक्तचेतसः तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि यस्माद् या गतिः अक्षरात्मिका दुःखं सा देहवद्भिः देहाभिमानवद्भिः अवाप्यते। अतः क्लेशः अधिकतरः। अक्षरोपासकानां यद्वर्तनं तदुपरिष्टाद् वक्ष्यामः। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते। ये तु सर्वाणि कर्माणि मयि ईश्वरे सन्न्यस्य मत्पराः अहं परो येषां ते मत्पराः सन्तः अनन्येन एव अविद्यमानम् अन्यत् आलम्बनं विश्वरूपं देवम् आत्मानं मुक्त्वा यस्य सः अनन्यः तेन अनन्येन एव केवलेन योगेन समाधिना मां ध्यायन्तः चिन्तयन्तः उपासते। तेषां किं तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां तेषां मदुपासनैकपराणाम् अहम् ईश्वरः समुद्धर्ता। कुत इति आह मृत्युसंसारसागरात् मृत्युयुक्तः संसारो मृत्युसंसारः स एव सागर इव सागरो दुरुत्तरत्वात् तस्माद् मृत्युसंसारसागरादहं तेषां समुद्धर्ता भवामि न चिरात् किं तर्हि क्षिप्रमेव हे पार्थ मयि आवेशितचेतसां मयि विश्वरूपे आवेशितं समाहितं प्रवेशितं चेतो येषां ते मयि आवेशितचेतसः तेषां यत एवं तस्मात् मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वन्न संशयः। मयि एव विश्वरूपे ईश्वरे मनः संकल्पविकल्पात्मकम् आधत्स्व स्थापय मयि एव अध्यवसायं कुर्वतीं बुद्धिम् आधत्स्व निवेशय ततः ते किं स्यादिति शृणु। निवसिष्यसि निवत्स्यसि निश्चयेन मदात्मना मयि निवासं करिष्यसि एव अतः शरीरपातादूर्ध्वं न संशयः अत्र न कर्तव्यः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अथ एवं यथा अवोचाम तथा मयि चित्तं समाधातुं स्थापयितुं स्थिरम् अचलं न शक्नोषि चेत् ततः पश्चात् अभ्यासयोगेन चित्तस्य एकस्मिन् आलम्बने सर्वतः समाहृत्य पुनः पुनः स्थापनम् अभ्यासः। तत्पूर्वको योगः समाधानलक्षणः। तेन अभ्यासयोगेन मां विश्वरूपम् इच्छ प्रार्थयस्व आप्तुं प्राप्तुं हे धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अभ्यासे अपि असमर्थः असि अशक्तः असि तर्हि मत्कर्म परमो भव मदर्थं कर्म मत्कर्म तत्परमो मत्कर्म प्रधानः इत्यर्थः। अभ्यासेन विना मदर्थमपि कर्माणि केवलं कुर्वन् सिद्धिं सत्त्वशुद्धियोगज्ञानप्राप्तिद्वारेण अवाप्स्यसि। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। अथ पुनः एतदपि यद् उक्तं कर्म मत्परत्वं मत्कर्मपरमत्वं तत्कर्तुम् अशक्तः असि मद्योगम् आश्रितो मयि क्रियमाणानि कर्माणि सन्न्यस्य यत्करणं तेषाम् अनुष्ठानं समद्योगः। तमाश्रितः सन् सर्वकर्मफलत्यागं सर्वेषां कर्मणां फलसन्न्यासं सर्वकर्मफलत्यागं ततः अनन्तरं कुरु यतात्मवान् संयतचित्तः सन्नित्यर्थः। इदानीं सर्वकर्मफलत्यागं स्तौति। श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागात् शान्तिरनन्तरम्। श्रेयो हि प्रशस्यतरं ज्ञानं कस्मात् अविवेकपूर्वकादभ्यासात् तस्मादपि ज्ञानात् ज्ञानपूर्वकं ध्यानं विशिष्यते।
ज्ञानवतो ध्यानादपि कर्मफलत्यागो विशिष्यते इति अनुषज्यते। एवं कर्मफलत्यागात् पूर्वविशेषणवतः शान्तिः उपशमः सहेतुकस्य संसारस्य अनन्तरमेव स्यात्, न तु कालान्तरम् अपेक्षते। अज्ञस्य कर्मणि प्रवृत्तस्य पूर्वोपदिष्टोपायानुष्ठानाशक्तौ सर्वकर्मणां फलत्यागः श्रेयस्साधनमुपदिष्टं न प्रथमम् एव। अतः च श्रेयो हि ज्ञानम् अभ्यासादिति उत्तरोत्तरविशिष्टत्वोपदेशेन सर्वकर्मफलत्यागः स्तूयते साधनानुष्ठान अशक्तौ अनुष्ठेयत्वेन श्रुतत्वात्। केन साधर्मेण स्तुतिः यदा सर्वे प्रमुच्यन्ते इति सर्वकामप्रहाणात् अमृतत्वमुक्तं तत्प्रसिद्धं। कामाश्च सर्वे श्रौतस्मार्थ सर्वकर्मणां फलानि तत्यागे च विदुषो ज्ञाननिष्ठस्य अनन्तरा एव शान्तिः इति। सर्वकामत्यागसामान्यम् अज्ञकर्मफलत्यागस्य अस्ति इति तत्सामान्यात् सर्वकर्मफलत्यागस्तुतिः इयं प्ररोचनार्था। यथा अगस्त्येन ब्राह्मणेन समुद्रः पीत इति इदानीन्तनाः अपि ब्राह्मणाः ब्राह्मणत्वसामान्यात् स्तूयन्ते। एवं कर्मफलत्यागात् कर्मयोगस्य श्रेयस्साधनत्वम् अभिहितम्। अत्र च आत्मेश्वरभेदमाश्रित्य विश्वरूपे ईश्वरे चेतस्समाधानलक्षणो योगः उक्तः, ईश्वरार्थं कर्मानुष्ठानादि च। अथैतदप्यशक्तोऽसि इति अज्ञानकार्यसूचनात् न अभेददर्शिनः अक्षरोपासकस्य कर्मयोगः उपपद्यते इति दर्शयति। तथा कर्मयोगिनः अक्षरोपासनानुपपत्तिं दर्शयति भगवान्। ते प्राप्नुवन्ति मामेव इति अक्षरोपासकानां कैवल्यप्राप्तो स्वातन्त्र्यमुक्त्वा इतरेषां पारतन्त्र्यम् ईश्वराधीनतां दर्शितवान् तेषामहं समुद्धर्ता इति। यदि हि ईश्वरस्य आत्मभूताः ते मताः अभेददर्शित्वात् अक्षररूपा एव ते इति समुद्धरणकर्मवचनं तान् प्रति अपेशलं स्यात्। यस्माच्च अर्जुनस्य अत्यन्तमेव हितैषी भगवान् तस्य सम्यक् दर्शन अनन्वितं कर्मयोगं भेददृष्टिमन्तम् एव उपदिशति। न च आत्मानम् ईश्वरं प्रमाणतो बुद्ध्वा कस्यचित् गुणभावं जिगमिषति कश्चित् विरोधात्। तस्मात् अक्षरोपासकानां सम्यक् दर्शननिष्ठानां सन्यासिनां त्यक्तसर्वैषणानाम् अद्वेष्टा सर्वभूतानाम् इत्यादि धर्मपूतं साक्षात् अमृतत्वस्य कारणं वक्ष्यामीति प्रवर्तते। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च, निर्ममो निरहङ्कारः समदुःखसुखः क्षमी। अद्वेष्टा सर्वभूतानां न द्वेष्टा आत्मनो दुःखहेतुमपि न किञ्चिद्वेष्टि सर्वाणि भूतानि आत्मत्वेन हि पश्यति। मैत्रो मित्रभावो मैत्री मित्रतया वर्तते इति मैत्रः। करुण एव च करुणा कृपा दुःखितेषु दया तद्वान् करुणः सर्वभूताभयप्रदः सन्यासी इत्यर्थः। निर्ममो मम प्रत्ययवर्जितो निरहंकारो निर्गताहं प्रत्ययः समदुःखसुखः समे सुखदुःखे द्वेषरागयोः अप्रवर्तके यस्य स समदुःखसुखः। क्षमी क्षमावान् आकृष्टः अभिहतो वा अविक्रिय एव आस्ते। सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः। मयि अर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः। सन्तुष्टः सततं नित्यं देहस्थितिकारणस्य लाभे अलाभे च उत्पन्नालं प्रत्ययः तथा गुणवल्लाभे विपर्ये च सन्तुष्टः सततं। योगी समाहितचित्तो यतात्मा संयतस्वभावो दृढनिश्चयो दृढः स्थिरो निश्चयः अध्यवसायो यस्यात्मतत्त्वविषये सः दृढनिश्चयः। मयि अर्पितमनोबुद्धिः संकल्पात्मकं मनः अध्यवसायलक्षणा बुद्धिः ते मय्येव अर्पिते स्थापिते यस्य सन्यासिनः स मयि अर्पितमनोबुद्धिः। यः ईदृशो मद्भक्तः स मे प्रियः। प्रियो हि ज्ञानिनोत्यर्थमहं स च मम प्रियः इति 7मे अध्याये सूचितं तदिह प्रपञ्च्यते। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यस्य च मे प्रियः। यस्मात् सन्यासिनो न उद्विजते न उद्वेगं गच्छति न संतप्यते न संक्षुभ्यते लोकः तथा लोकात् न उद्विजते च यः हर्षामर्षभयोद्वेगैः हर्षः च अमर्षः च भयं च उद्वेगश्च तैः हर्षामर्षभयोद्वेगैः मुक्तः। हर्षः प्रियलाभे अंतःकरणस्य उत्कर्षो रोमाञ्चनाश्रुपातादिलक्षणः। अमर्षः असहिष्णुता भयं त्रासः उद्वेगः उद्विग्नता तैः मुक्तो यः स च मे प्रियः। अनपेक्ष शुचिर्दक्ष उदासीनो गतव्यथः सर्वारंभपरित्यागी यो मद्भक्तः स मे प्रियः। देहेन्द्रियविषयसम्बन्धादिषु अपेक्षाविषयेषु अनपेक्षो निःस्पृहः शुचिः बाह्येन आभ्यन्तरेण च शौचेन सम्पन्नः दक्षः प्रत्युत्पन्नेषु कार्येषु सद्यो यथावत् प्रतिपत्तुं समर्थः। उदासीनो न कस्यचित् मित्रादेः पक्षं भजते यः स उदासीनो यतिः। गतव्यथो गतभयः सर्वारंभपरित्यागी आरभ्यन्ते इति आरम्भाः इहामुत्र फलभोगार्थानि कर्महेतूनि कर्माणि। उदासीनो
न कस्यचित् मित्रादेः पक्षं भजते यस्स उदासीनो यतिः गतव्यथो गतभयः सर्वारम्भपरित्यागी आरभ्यन्ते इति आरम्भाः इहामुत्रफलभोगार्थानि कामहेतूनि कर्माणि सर्वारम्भाः तान् परित्यक्तुं शीलम् अस्य इति सर्वारम्भपरित्यागी यो मद्भक्तः समे प्रियः किंच यो न हृष्यति न द्वेष्टि न शोचति न कांक्षति शुभाशुभपरित्यागी भक्तिमान् यः समे प्रियः यो न हृष्यति इष्टप्राप्तौ न द्वेष्टि अनिष्टप्राप्तौ न शोचति प्रियवियोगे न च अप्राप्तं कांक्षति शुभाशुभे कर्मणि परित्यक्तुं शीलम् अस्य इति शुभाशुभपरित्यागी भक्तिमान् यः समे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः समशत्रौ च मित्रे च तथा मानापमानयोः पूजापरिभवयोः शीतोष्णसुखदुःखेषु समः सर्वत्र च सङ्गवर्जितः किंच तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः तुल्यनिन्दास्तुतिः निन्दा च स्तुतिश्च निन्दास्तुती ते तुल्य यस्य सः तुल्यनिन्दास्तुतिः मौनी मौनवान् संयतवाक् सन्तुष्टो येन केनचित् शरीरस्थितिमात्रेण येन केनचिदाच्छन्नो येन केनचिदाशितः यत्र क्वचनशायी स्यात् तं देवा ब्राह्मणं विदुः इति किंच अनिकेतो निकेतः आश्रयो निवासो नियतो न विद्यते यस्य सः अनिकेतः अनागारः इत्यादि स्मृत्यन्तरात् स्थिरमतिः स्थिरा परमार्थवस्तुविषया मतिः यस्य सः स्थिरमतिः भक्तिमान् मे प्रियो नरः अद्वेष्टा सर्वभूतानाम् इत्यादिना अक्षरस्य उपासकानां निवृत्तसर्वैषणानां सन्यासिनां परमार्थज्ञाननिष्ठानां धर्मजातं प्रक्रान्तम् उपसंह्रियते ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धधाना मत्परमा भक्तास्तेतीव मे प्रियाः ये तु सन्यासिनो धर्म्यामृतं धर्मादनपेतं धर्म्यञ्च तदमृतञ्च तदमृतत्वहेतुत्वात् इदं यथोक्तम् अद्वेष्टा सर्वभूतानामित्यादिना पर्युपासते अनुतिष्ठन्ति श्रद्धधानाः सन्तः मत्परमा यथोक्तः अहम् अक्षरात्मा परमो निरतिशया गतिः येषां ते मत्परमा मद्भक्ताः च उत्तमां परमार्थज्ञानलक्षणां भक्तिमाश्रिताः ते अतीव मे प्रियाः प्रियो हि ज्ञानिनोत्यर्थम् इति यत् सूचितं तद्व्याख्याय इह उपसंहृतं भक्ताः ते अतीव मे प्रियाः इति यस्मात् धर्म्यामृतम् इदं यथोक्तम् अनुतिष्ठन् भगवतो विष्णोः परमेश्वरस्य अतीव मे प्रियो भवति तस्मादिदं धर्म्यामृतम् अनुष्ठेयं विष्णोः प्रियं परं धाम जिगमिषुणा इति वाक्यार्थः इति श्रीमहाभारते शतसाहस्र्यां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12ोऽध्यायः इति श्रीमत्परमहंसपरिव्राजकाचार्य गोविन्दभगवत्पूज्यपादशिष्य श्रीमच्छङ्करभगवतः कृतौ श्रीमद्भगवद्गीताभाष्ये भक्तियोगो नाम 12ोऽध्यायः। श्रीकृष्णार्पणमस्तु।